तथा तस्वेदविधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। स्वेदस्तापोपनाहोष्म द्रवभेदाच्चतुर्विधः। तापोग्नितप्तवसन हालहस्ततलादिभिः स्वेदस्तापोपनाहोष्म द्रवभेदाच्चतुर्विधः। तापोग्नितप्तवसनफालहस्ततलादिभिः स्वेदस्तापोपनाहोष्म द्रवभेदाच्चतुर्विधः। तापोग्नितप्तवसनफालहस्ततलादिभिः स्वेदस्तापोपनाहोष्म द्रवभेदाच्चतुर्विधः। तापोग्नितप्तवसनफालहस्ततलादिभिः उपनाहो वचाकिन्व शताः वा देवदारुभिः धान्यैः समस्तैर्गन्धैश्च रास्नैरण्डजटामिषैः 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 उद्रिक्तलवणैः स्नेह चुक्रतक्रपयः प्लुतैः केवले पवने श्लेष्म संसृष्टे सुरसादिभिः उद्रिक्तलवणैः स्नेह चुक्रतक्रपयः प्लुतैः केवले पवने श्लेष्म संसृष्टे सुरसादिभिः उद्रिक्तलवणैः स्नेह चुक्रतक्रपयः प्लुतैः केवले पवने श्लेष्म संसृष्टे सुरसादिभिः उद्रिक्तलवणैः स्नेह चुक्रतक्रपयः प्लुतैः केवले पवने श्लेष्म संसृष्टे सुरसादिभिः पित्तेन पद्मकाद्यैस्तु साल्वणाख्यैः पुनः पुनः स्निग्धोष्णवीर्यैर्मृदुभिः चर्मपट्टैरपूतिभिः पित्तेन पद्मकाद्यैस्तु साल्वणाख्यैः पुनः स्निग्धोष्णवीर्यैर्मृदुभिश्चर्मपट्टैरपूतिभिः पित्तेन पद्मकाद्यैस्तु साल्वणाख्यैः पुनः स्निग्धोष्णवीर्यैर्मृदुभिश्चर्मपट्टैरपूतिभिः पित्तेन पद्मकाद्यैस्तु साल्वणाख्यैः पुनः स्निग्धोष्णवीर्यैर्मृदुभिश्चर्मपट्टैरपूतिभिः अलाभे वातजित्पत्र कौशेयाविकशाटकैः बद्धं रात्रौ दिवा मुञ्चेद्रात्रौ दिवाकृतम्
मुञ्चेद्रात्रौ दिवाकृतम् अलाभे वातजित्पत्रकौशेयाविकशाटकैः अलाभे वातजित्पत्रकौशेयाविकशाटकैः बद्धं रात्रौ दिवा मुञ्चेन्मुञ्चेद्रात्रौ दिवाकृतम् बद्धं रात्रौ दिवा मुञ्चेन्मुञ्चेद्रात्रौ दिवाकृतम् अलाभे वातजित्पत्रकौशेयाविकशाटकैः बद्धं रात्रौ दिवा मुञ्चेन्मुञ्चेद्रात्रौ दिवाकृतम् अलाभे वातजित्पत्रकौशेयाविकशाटकैः बद्धं रात्रौ दिवा मुञ्चेन्मुञ्चेद्रात्रौ दिवाकृतम् ऊष्मातूत्कारिकालोष्ट कपालोपलपांसुभिः पत्रभङ्गेन धान्येन करीषसि कतातुषैः ऊष्मातूत्कारिकालोष्टकपालोपलपांसुभिः पत्रभङ्गेन धान्येन करीषसि कतातुषैः ऊष्मातूत्कारिकालोष्टकपालोपलपांसुभिः पत्रभङ्गेन धान्येन करीषसि कतातुषैः ऊष्मातूत्कारिकालोष्टकपालोपलपांसुभिः पत्रभङ्गेन धान्येन करीषसि कतातुषैः अनेकोपायसन्तप्तैः प्रयोज्यो देशकालतः शिग्रुवारणकैरण्ड करञ्जसुरसार्जकात् अनेकोपायसन्तप्तैः प्रयोज्यो देशकालतः शिग्रुवारणकैरण्डकरञ्जसुरसार्जकात् अनेकोपायसन्तप्तैः प्रयोज्यो देशकालतः शिग्रुवारणकैरण्डकरञ्जसुरसार्जकात् अनेकोपायसन्तप्तैः प्रयोज्यो देशकालतः शिग्रुवारणकैरण्डकरञ्जसुरसार्जकात् शिरीशवासा वंशार्क मालती दीर्घवृन्ततः पत्रभङ्गैर्वचाद्यैश्च मांसैश्चानूपवारिजैः शिरीशवासा वंशार्कमालती दीर्घवृन्ततः पत्रभङ्गैर्वचाद्यैश्च मांसैश्चानूपवारिजैः शिरीशवासा वंशार्कमालती दीर्घवृन्ततः पत्रभङ्गैर्वचाद्यैश्च मांसैश्चानूपवारिजैः शिरीशवासा वंशार्कमालती दीर्घवृन्ततः पत्रभङ्गैर्वचाद्यैश्च मांसैश्चानूपवारिजैः दशमूलेन च पृथक् सहितैर्वा यथामलम् स्नेहवद्भिः सुराशुक्त वारिक्षीरादिसाधितैः दशमूलेन च पृथक् सहितैर्वा यथामलम् स्नेहवद्भिः सुराशुक्तवारिक्षीरादिसाधितैः
दशमूलेन च पृथक् सहितैर्वा यथामलं स्नेहवद्भिः सुराशुक्तवारिक्षीरादिसाधितैः दशमूलेन च पृथक् सहितैर्वा यथामलम् स्नेहवद्भिः सुराशुक्तवारिक्षीरादिसाधितैः कुम्भीर्गलन्तीर्नाडीर्वा पूरयित्वा रुजार्दितम् वाससाच्छादितं गात्रम् स्निग्धं सिञ्चेद्यथा सुखम् कुम्भीर्गलन्तीर्नाडीर्वा पूरयित्वा रुजार्दितम् वाससाच्छादितं गात्रं स्निग्धं सिञ्चेद्यथा सुखम् कुम्भीर्गलन्तीर्नाडीर्वा पूरयित्वा रुजार्दितम् वाससाच्छादितं गात्रं स्निग्धं सिञ्चेद्यथा सुखम् कुम्भीर्गलन्तीर्नाडीर्वा पूरयित्वा रुजार्दितम् वाससाच्छादितं गात्रं स्निग्धं सिञ्चेद्यथा सुखम् तैरेव वाद्रवैः पूर्णम् कुण्डं सर्वाङ्गगे निले अवगाह्यातुरस्तिष्ठेत् हर्षः कृच्छ्रादिरुक्षु च तैरेव वाद्रवैः पूर्णं कुण्डं सर्वाङ्गगे निले अवगाह्यातुरस्तिष्ठेदर्शः कृच्छ्रादिरुक्षु च तैरेव वाद्रवैः पूर्णं कुण्डं सर्वाङ्गगे निले अवगाह्यातुरस्तिष्ठेदर्शः कृच्छ्रादिरुक्षु च तैरेव वाद्रवैः पूर्णं कुण्डं सर्वाङ्गगे निले अवगाह्यातुरस्तिष्ठेदर्शः कृच्छ्रादिरुक्षु च निवातेऽन्तर्बहिस्निग्धः जीर्णान्न स्वेदमाचरेत् व्याधिव्याधितदेशर्तु वशान्मध्यवरावरम् निवातेऽन्तर्बहिस्निग्धो जीर्णान्न स्वेदमाचरेत् व्याधिव्याधितदेशर्तु वशान्मध्यवरावरम् निवातेऽन्तर्बहिस्निग्धो जीर्णान्न स्वेदमाचरेत् व्याधिव्याधितदेशर्तु वशान्मध्यवरावरम् निवातेऽन्तर्बहिस्निग्धो जीर्णान्न स्वेदमाचरेत् व्याधिव्याधितदेशर्तु वशान्मध्यवरावरम् कफार्तो रूक्षणं रूक्षः रूक्षस्निग्धं कफानिले आमाशयगते वायौ कफे पक्वाशयाश्रिते कफार्तो रूक्षणं रूक्षो रूक्षस्निग्धं कफानिले आमाशयगते वायौ कफे पक्वाशयाश्रिते कफार्तो रूक्षणं रूक्षो रूक्षस्निग्धं कफानिले आमाशयगते वायौ कफे पक्वाशयाश्रिते कफार्तो रूक्षणं रूक्षो रूक्षस्निग्धं
स्निग्धं कफानिले आमाशयगते वायौ कफे पक्वाशयाश्रिते रूक्षपूर्वं तथा स्नेहः रूक्षपूर्वं तथा स्नेहः पूर्वं स्थानानुरोधतः पूर्वं स्थानानुरोधतः अल्पं वंशनयो स्वल्पम् अल्पं वंशनयो स्वल्पं दृङ्मुष्कहृदयेन वा दृङ्मुष्कहृदयेन वा रूक्षपूर्वं तथा स्नेहपूर्वं स्थानानुरोधतः रूक्षपूर्वं तथा स्नेहपूर्वं स्थानानुरोधतः अल्पं वंशनयो स्वल्पं दृङ्मुष्कहृदयेन वा अल्पं वंशनयो स्वल्पं दृङ्मुष्कहृदयेन वा रूक्षपूर्वं तथा स्नेहपूर्वं स्थानानुरोधतः अल्पं वंशनयो स्वल्पं दृङ्मुष्कहृदयेन वा रूक्षपूर्वं तथा स्नेहपूर्वं स्थानानुरोधतः अल्पं वंशनयो स्वल्पं दृङ्मुष्कहृदयेन वा शीतशूलक्षये स्विन्नः शीतशूलक्षये स्विन्नः जातेऽङ्गानां च मार्दवे जातेऽङ्गानां च मार्दवे स्याच्छनैर्वृदितस्नातः स्याच्छनैर्वृदितस्नातः ततः स्नेहविधिं भजेत् ततः स्नेहविधिं भजेत् शीतशूलक्षये स्विन्नो जातेऽङ्गानां च मार्दवे शीतशूलक्षये स्विन्नो जातेऽङ्गानां च मार्दवे स्याच्छनैर्वृदितस्नातस्ततः स्नेहविधिं भजेत् स्याच्छनैर्वृदितस्नातस्ततः स्नेहविधिं भजेत् शीतशूलक्षये स्विन्नो जातेऽङ्गानां च मार्दवे स्याच्छनैर्वृदितस्नातस्ततः स्नेहविधिं भजेत् शीतशूलक्षये स्विन्नो जातेऽङ्गानां च मार्दवे स्याच्छनैर्वृदितस्नातस्ततः स्नेहविधिं भजेत् पित्तास्रकोपतृन्मूर्च्छा पित्तास्रकोपतृन्मूर्च्छा स्वराङ्गसदनभ्रमाः स्वराङ्गसदनभ्रमाः सन्धिपीडाज्वरस्याव सन्धिपीडाज्वरस्याव रक्तमण्डलदर्शनम् रक्तमण्डलदर्शनम् पित्तास्रकोपतृन्मूर्च्छा स्वराङ्गसदनभ्रमाः पित्तास्रकोपतृन्मूर्च्छा स्वराङ्गसदनभ्रमाः सन्धिपीडाज्वरस्याव रक्तमण्डलदर्शनम् सन्धिपीडाज्वरस्याव रक्तमण्डलदर्शनम् पित्तास्रकोपतृन्मूर्च्छा स्वराङ्गसदनभ्रमाः सन्धिपीडाज्वरस्याव रक्तमण्डलदर्शनम् पित्तास्रकोपतृन्मूर्च्छा स्वराङ्गसदनभ्रमाः सन्धिपीडाज्वरस्याव रक्तमण्डलदर्शनम् स्वेदातियोगाच्छर्दिश्च स्वेदातियोगाच्छर्दिश्च तत्र स्तम्भनमौषधम् तत्र स्तम्भनमौषधम् विषक्षाराज्ञतीसार विषक्षाराज्ञतीसार छर्दिमोहातुरेषु च छर्दिमोहातुरेषु च स्वेदातियोगाच्छर्दिश्च तत्र स्तम्भनमौषधम् स्वेदातियोगाच्छर्दिश्च तत्र स्तम्भनमौषधम् विषक्षाराज्ञतीसारच्छर्दिमोहातुरेषु च विषक्षाराज्ञतीसारच्छर्दिमोहातुरेषु च स्वेदातियोगाच्छर्दिश्च तत्र स्तम्भनमौषधम् विषक्षाराज्ञतीसारच्छर्दिमोहातुरेषु च स्वेदातियोगाच्छर्दिश्च तत्र स्तम्भनमौषधम् विषक्षाराज्ञतीसारच्छर्दिमोहातुरेषु च स्वेदनं गुरुतीक्ष्णोष्णम् स्वेदनं गुरुतीक्ष्णोष्णम् प्रायस्तम्भनमन्यथा प्रायस्तम्भनमन्यथा
द्रवस्थिरसरस्निग्ध द्रवस्थिरसरस्निग्ध रूक्षसूक्ष्मं च भेषजम् रूक्षसूक्ष्मं च भेषजम् स्वेदनं कुरु तीक्ष्णोष्णं प्रायस्तम्भनमन्यथा स्वेदनं कुरु तीक्ष्णोष्णं प्रायस्तम्भनमन्यथा द्रवस्थिरसरस्निग्धरूक्षसूक्ष्मं च भेषजम् द्रवस्थिरसरस्निग्धरूक्षसूक्ष्मं च भेषजम् स्वेदनं कुरु तीक्ष्णोष्णं प्रायस्तम्भनमन्यथा द्रवस्थिरसरस्निग्धरूक्षसूक्ष्मं च भेषजम् स्वेदनं कुरु तीक्ष्णोष्णं प्रायस्तम्भनमन्यथा द्रवस्थिरसरस्निग्धरूक्षसूक्ष्मं च भेषजम् स्वेदनं स्तम्भनं श्लक्ष्णं स्वेदनं स्तम्भनं श्लक्ष्णम् रूक्षसूक्ष्मसरद्रवम् रूक्षसूक्ष्मसरद्रवम् प्रायस्तिक्तं कषायं च प्रायस्तिक्तं कषायं च मधुरं च समासतः मधुरं च समासतः स्वेदनं स्तम्भनं श्लक्ष्णं रूक्षसूक्ष्मसरद्रवम् स्वेदनं स्तम्भनं श्लक्ष्णं रूक्षसूक्ष्मसरद्रवम् प्रायस्तिक्तं कषायं च मधुरं च समासतः प्रायस्तिक्तं कषायं च मधुरं च समासतः स्वेदनं स्तम्भनं श्लक्ष्णं रूक्षसूक्ष्मसरद्रवम् प्रायस्तिक्तं कषायं च मधुरं च समासतः स्वेदनं स्तम्भनं श्लक्ष्णं रूक्षसूक्ष्मसरद्रवम् प्रायस्तिक्तं कषायं च मधुरं च समासतः स्तम्भितस्याद्बले लब्धे स्तम्भितस्याद्बले लब्धे यथोक्तामयसंशयात् यथोक्तामयसंशयात् स्तम्भत्वक्स्नायुसङ्कोच स्तम्भत्वक्स्नायुसङ्कोच कम्पहृद्वाघनुग्रहैः कम्पहृद्वाघनुग्रहैः स्तम्भितस्याद्बले लब्धे यथोक्तामयसंशयात् स्तम्भितस्याद्बले लब्धे यथोक्तामयसंशयात् स्तम्भत्वक्स्नायुसङ्कोच कम्पहृद्वाघनुग्रहैः स्तम्भत्वक्स्नायुसङ्कोच कम्पहृद्वाघनुग्रहैः स्तम्भितस्याद्बले लब्धे यथोक्तामयसंशयात् स्तम्भत्वक्स्नायुसङ्कोच कम्पहृद्वाघनुग्रहैः स्तम्भितस्याद्बले लब्धे यथोक्तामयसंशयात् स्तम्भत्वक्स्नायुसङ्कोच कम्पहृद्वाघनुग्रहैः पादौष्ठत्वक्करैश्यावैः पादौष्ठत्वक्करैश्यावैः अतिस्तम्भितमादिशेत् अतिस्तम्भितमादिशेत् न स्वेदयेदतिस्थूल न स्वेदयेदतिस्थूल रूक्षदुर्बलमूर्च्छितान् रूक्षदुर्बलमूर्च्छितान् पादौष्ठत्वक्करैश्यावैरतिस्तम्भितमादिशेत् पादौष्ठत्वक्करैश्यावैरतिस्तम्भितमादिशेत् न स्वेदयेदतिस्थूलरूक्षदुर्बलमूर्च्छितान् न स्वेदयेदतिस्थूलरूक्षदुर्बलमूर्च्छितान् पादौष्ठत्वक्करैश्यावैरतिस्तम्भितमादिशेत् न स्वेदयेदतिस्थूलरूक्षदुर्बलमूर्च्छितान् पादौष्ठत्वक्करैश्यावैरतिस्तम्भितमादिशेत् न स्वेदयेदतिस्थूलरूक्षदुर्बलमूर्च्छितान् स्तम्भनीयक्षतक्षीण स्तम्भनीयक्षतक्षीण श्याममद्यविकारिणः श्याममद्यविकारिणः तिमिरोदरविसर्प तिमिरोदरविसर्प कुष्ठशोषाढ्यरोगिणः कुष्ठशोषाढ्यरोगिणः स्तम्भनीयक्षतक्षीणक्षाममद्यविकारिणः स्तम्भनीयक्षतक्षीणक्षाममद्यविकारिणः तिमिरोदरविसर्प कुष्ठशोषाढ्यरोगिणः तिमिरोदरविसर्प कुष्ठशोषाढ्यरोगिणः स्तम्भनीयक्षतक्षीणक्षाममद्यविकारिणः
तिमिरोदरविसर्पकुष्ठशोषाढ्यरोगिणः स्तम्भनीयक्षतक्षीणक्षाममद्यविकारिणः तिमिरोदरविसर्पकुष्ठशोषाढ्यरोगिणः पीतदुग्धदधिस्नेह मधून् कृतविरेचनान् मधून् कृतविरेचनान् भ्रष्टदग्धगुदग्लानि क्रोधशोकभयार्दितान् क्रोधशोकभयार्दितान् पीतदुग्धदधिस्नेहमधून् कृतविरेचनान् पीतदुग्धदधिस्नेहमधून् कृतविरेचनान् भ्रष्टदग्धगुदग्लानि क्रोधशोकभयार्दितान् भ्रष्टदग्धगुदग्लानि क्रोधशोकभयार्दितान् पीतदुग्धदधिस्नेहमधून् कृतविरेचनान् भ्रष्टदग्धगुदग्लानि क्रोधशोकभयार्दितान् पीतदुग्धदधिस्नेहमधून् कृतविरेचनान् भ्रष्टदग्धगुदग्लानि क्रोधशोकभयार्दितान् सुतृष्णाकामलापाण्डु क्षुतृष्णाकामलापाण्डु मेहिनः पित्तपीडितान् मेहिनः पित्तपीडितान् गर्भिणीं पुष्पितां सूतां गर्भिणीं पुष्पितां सूतां मृदुचात्यैके गदे मृदुचात्यैके गदे सुतृष्णाकामलापाण्डुमेहिनः पित्तपीडितान् क्षुतृष्णाकामलापाण्डुमेहिनः पित्तपीडितान् गर्भिणीं पुष्पितां सूतां मृदुचात्यैके गदे गर्भिणीं पुष्पितां सूतां मृदुचात्यैके गदे सुतृष्णाकामलापाण्डुमेहिनः पित्तपीडितान् गर्भिणीं पुष्पितां सूतां मृदुचात्यैके गदे क्षुतृष्णाकामलापाण्डुमेहिनः पित्तपीडितान् गर्भिणीं पुष्पितां सूतां मृदुचात्यैके गदे श्वासकाशप्रतिश्याय श्वासकाशप्रतिश्याय हिद्माध्मानविबन्धिषु हिद्माध्मानविबन्धिषु स्वरभेदानिलव्याधि स्वरभेदानिलव्याधि श्लेष्मामस्तम्भगौरवे श्लेष्मामस्तम्भगौरवे श्वासकाशप्रतिश्याय हिद्माध्मानविबन्धिषु श्वासकाशप्रतिश्याय हिद्माध्मानविबन्धिषु स्वरभेदानिलव्याधि श्लेष्मामस्तम्भगौरवे स्वरभेदानिलव्याधि श्लेष्मामस्तम्भगौरवे श्वासकाशप्रतिश्याय हिद्माध्मानविबन्धिषु स्वरभेदानिलव्याधि श्लेष्मामस्तम्भगौरवे श्वासकाशप्रतिश्याय हिद्माध्मानविबन्धिषु स्वरभेदानिलव्याधि श्लेष्मामस्तम्भगौरवे अङ्गमर्दकटीपार्श्व अङ्गमर्दकटीपार्श्व पृष्ठकुक्षिहनुग्रहे पृष्ठकुक्षिहनुग्रहे महत्त्वे मुष्कयोः खल्याम् महत्त्वे मुष्कयोः कल्याम् आयामे वातकण्टके आयामे वातकण्टके अङ्गमर्दकटीपार्श्व पृष्ठकुक्षिहनुग्रहे अङ्गमर्दकटीपार्श्व पृष्ठकुक्षिहनुग्रहे महत्त्वे मुष्कयोः खल्यामायामे वातकण्टके महत्त्वे मुष्कयोः खल्यामायामे वातकण्टके अङ्गमर्दकटीपार्श्व पृष्ठकुक्षिहनुग्रहे महत्त्वे मुष्कयोः खल्यामायामे वातकण्टके अङ्गमर्दकटीपार्श्व पृष्ठकुक्षिहनुग्रहे महत्त्वे मुष्कयोः खल्यामायामे वातकण्टके मूत्रकृच्छ्रार्बुदग्रन्थि मूत्रकृच्छ्रार्बुदग्रन्थि शुक्राघाताढ्यमारुते शुक्राघाताढ्यमारुते स्वेदं यथा यथं कुर्यात् स्वेदं यथा यथं कुर्यात् तदौषधविभागतः तदौषधविभागतः
मूत्रकृच्छ्रार्बुदग्रन्थिशुक्राघाताढ्यमारुते मूत्रकृच्छ्रार्बुदग्रन्थिशुक्राघाताढ्यमारुते स्वेदं यथा यथं कुर्यात् तदौषधविभागतः स्वेदं यथा यथं कुर्यात् तदौषधविभागतः मूत्रकृच्छ्रार्बुदग्रन्थिशुक्राघाताढ्यमारुते स्वेदं यथा यथं कुर्यात् तदौषधविभागतः मूत्रकृच्छ्रार्बुदग्रन्थिशुक्राघाताढ्यमारुते स्वेदं यथा यथं कुर्यात् तदौषधविभागतः स्वेदोहितस्त्वनाग्नेयः स्वेदोहितस्त्वनाग्नेयः वाते मेदः कफावृते वाते मेदः कफावृते स्वेदोहितस्त्वनाग्नेयो वाते मेदः कफावृते स्वेदोहितस्त्वनाग्नेयो वाते मेदः कफावृते निवातं गृहमायासः निवातं गृहमायासः गुरुप्रावरणं भयम् गुरुप्रावरणं भयम् उपनाहाहवक्रोधात् उपनाहाहवक्रोधा भूरिपानं क्षुधातपः भूरिपानं क्षुधातपः निवातं गृहमायासो गुरुप्रावरणं भयम् निवातं गृहमायासो गुरुप्रावरणं भयम् उपनाहाहवक्रोधा भूरिपानं क्षुधातपः उपनाहाहवक्रोधा भूरिपानं क्षुधातपः निवातं गृहमायासो गुरुप्रावरणं भयम् उपनाहाहवक्रोधा भूरिपानं क्षुधातपः निवातं गृहमायासो गुरुप्रावरणं भयम् उपनाहाहवक्रोधा भूरिपानं क्षुधातपः स्नेहक्लिन्नाः कोष्ठगाधातु गावा स्नेहक्लिन्नाः कोष्ठगाधातु गावा स्रोतोलीना ये च शाखास्थिसंस्थाः स्रोतोलीना ये च शाखास्थिसंस्थाः दोषास्वेदैस्ते द्रवीकृत्य कोष्ठम् दोषास्वेदैस्ते द्रवीकृत्य कोष्ठम् नीता सम्यक् शुद्धिभिर्निह्रियन्ते नीता सम्यक् शुद्धिभिर्निह्रियन्ते स्नेहक्लिन्नाः कोष्ठगाधातु गावा स्रोतोलीना ये च शाखास्थिसंस्थाः स्नेहक्लिन्नाः कोष्ठगाधातु गावा स्रोतोलीना ये च शाखास्थिसंस्थाः दोषास्वेदैस्ते द्रवीकृत्य कोष्ठम् नीता सम्यक् शुद्धिभिर्निह्रियन्ते दोषास्वेदैस्ते द्रवीकृत्य कोष्ठम् नीता सम्यक् शुद्धिभिर्निह्रियन्ते स्नेहक्लिन्नाः कोष्ठगाधातु गावा स्रोतोलीना ये च शाखास्थिसंस्थाः दोषास्वेदैस्ते द्रवीकृत्य कोष्ठम् नीता सम्यक् शुद्धिभिर्निह्रियन्ते स्नेहक्लिन्नाः कोष्ठगाधातु गावा स्रोतोलीना ये च शाखास्थिसंस्थाः दोषास्वेदैस्ते द्रवीकृत्य कोष्ठम् नीता सम्यक् शुद्धिभिर्निह्रियन्ते इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने स्वेदविधिर्नाम 17 अध्यायः।